अथ तृतीयोऽध्यायः। सूत उवाच जगृहे पौरुषं रूपं भगवान् महदादिभिः सम्भूतं षोडशकलमादो लोकसिशिक्षया जस्यांभसि शयानस्य योगनिद्रां वितन्वतः नाभिरिद्याम्बुजादासीद् ब्रह्मा विश्वसृजाम्पतिः यस्या वयावसंस्थानैः कल्पितो लोकविस्तरः तद्वै भगवतो रूपं विशुद्धं सत्त्वमूर्जितम् पश्यान्तदो रूपमदभ्रुचक्षुषा सहस्रपादोरुभुजाननाद्भुतं सहस्रमूर्धश्रवणाक्षिनासिकं सहस्रमौलाम्बरकुण्डलोल्लसत् एतन्नानावताराणां निधानां बीजमव्ययम् यस्यांसांसेन सृज्यन्ते देवतिर्यं नरादयः स एव प्रथमं देवः कौमारं सर्गमास्थितः चचार दुश्चरं ब्रह्मा ब्रह्मचर्यमखण्डितं द्वितीयं तु भवायास्य रसातलगतां महीम् उद्भरिष्यन्नुपादत्त यज्ञेशः सौकरं वपुः तृतीय मृषि सर्गं च देवर्षित्वमुपेति सः तन्त्रं सात्वतमाचष्ट निष्कर्मां कर्मणां यतः तुर्ये धर्मकलासर्गे नर नारायणावृषि भूत्वात्मोपशमोपेत मकरोद् दुश्चरं तपः पञ्चमः कपिलो नाम सिद्धे सह कालविप्लुतं प्रोवाचा सूरये सांख्यं तत्त्वग्रामा विनिर्णयं षष्ठे अत्रेरपत्यत्वं वृतः प्राप्तो न सूयया आन्वीक्षिकीमलर्काय प्रह्लादादिभ्य ऊचिवान् ततः सप्तम आकृत्यां रुचिर्सज्ञोऽभ्यजायत स यामाद्योह सुरगणैरपात् सायम्भुरान्तरम् अष्टमे मेरुदेव्यां तु नाभिर्जात उरुक्रमः दर्शयन् वर्तधीराणां सर्वाश्रमनमस्कृतं ऋषिभिर्याचितो भेजे नवमं पार्थिवं वपुः दुग्धे मामोषधिर्विप्रास् तेनायं स उसत्तमः रूपं स जगृहे मात्स्यं चाक्षुषोदधिसंप्लवे नाव्यरोप्य महिमय्य माप्याद्वैव स्वताङ्मनुं सूरासुराणामुदधिं मथ्रिनताङ् मन्दराचलं दध्रे कमठरूपेण पृष्ठ एकादशो विभुः धान्वन्तरं द्वादशं त्रयोदशममेव च अपाययत् सुरान्यान्यं मोहिन्यां मोहयन् स्त्रिया चतुर्दशं नारसिंहं बिभ्रद्दैत्यमूर्जितं ददार करजैर्वक्ष सोरकाङ्कटकृद् यथा पञ्चदशं वामनङ्कं कृत्वा गादाध्वरं वलेः पदत्रयं याचमानः प्रत्यादित्सुष्टिविष्टपम् अवतारे षोडशमे पश्यन् ब्रह्मा द्रुहो नृपान् त्रिसप्त कृत्वा कुपितो निच्छत्रा मकरोन्महिं ततः सप्तदशो जातः सत्यवतां पराशरात् चक्रे वेदतरोः शाखा दृष्ट्वा पुंसोल्पमेधसः नरदेवत्वमापन्नः सूरकार्याचिकीर्षया समुद्रनिग्रहादीनि चक्रे वीर्यान्यतः परम् एकोनविंशे विंशतिमे वृष्णीषु प्राप्य जन्मनि रामकृष्णाविति भुवो भगवान् हरद्भरं ततः कलौ सम्प्रवृत्ते सम्मोहाय सुरद्विषां बुद्धौ नाम्ना जनसूतः कीकटेषु भविष्यति अथासो युगसन्ध्यायं दस्युप्रायेषु राजसु जनिता विष्णु यशसो नाम्ना कल्किर्जगत्पतिः अवताराध्यसाङ्ख्येया हरेः सत्त्वनिधे द्विजः यथा विदासिनः कुल्यः सरसः स्युः सहस्रशः ऋषयो मनवो देवा मनुपुत्रा महोजसः कलः सर्वे हरेरेव सप्रजापतयस्तथा एते चांसकलाः पुंसः
कृष्णस्तु भगवान् स्वयं इंद्रारि व्याकुलं लोकं मीढ़यन्ति युगे युगे जन्म गुज्यं भगवतो य एतत् प्रयतो नरः सायं प्रात्रे गृणन् भक्त्या दुःख्यग्रामाद् विमुच्यते एतद् रूपं भगवतो ज्यारूपस्य चिदात्मनः माया गुणैर्विरचितं महदादिभिरात्मनि यथा नभसि मोघाघौ रेणुर्वापार्थिवौ निले एवं द्रष्टरि दृश्यत्वा मारोपितमभूद्भिः अतः परं यदव्यक्त मव्यूढ़ गुण बुझ्यतम अदृष्टा श्रुतवस्तत्वात् सजीवो यत् पुनर्भवः यत्रे मे सदसद्रूपे प्रतिसिद्धे स्वसंविदा अविद्ययात्मनि कृते इति तद्ब्रह्मदर्शनम् यद्योश्यो परता देवी माया वैशारदीमतिः संपन्नः एवेति विदुर महिम्निः स्वे महीयते एवं जन्मानि कर्माणि ज्ञाकर्तु रजनस्य च वर्णयन्ति स्म कवयो वेद गुज्यानि ऋत्पतेः सवा इदं विश्व ममोघलीलः सृजत्यवत्यन्ति न सज्जतेऽस्मिन् भूतेषु चान्तर्हित आत्मतन्त्रः सार्वर्गिकं जिघ्रति षड्गुणेशः न चास्य कश्चिन्निपुणेन धातु रवेति जन्तुः कुमनीस ऊतिः नामानि रूपाणि मनोवचोभिः सन्वन्त्वतो नटचर्जमाविवाग्यः सवेदधातुः पदवीं परस्य दुरान्तवीर्यस्य रथाङ्गपाणिः यो मायया सन्ततयानुवृत्त्या भजेत तत्पादसरोजगन्धम् अथेह धन्या भगवन्त इत्थं यद्वासुदेवे खिलो लोकनाते कुर्वन्ति सर्वात्मकमात्मभावं न यत्र भूयः परिवर्त उग्रः इदं भागवतं नाम पुराणं ब्रह्मसंहितं उत्तमश्लोकचरितं चकार भगवान् ऋषिः निःश्रेयसाय लोकस्य धन्यं स्वस्तायनं महत् तदिदं ग्राह्ययामास सूतमात्मावतांबरं सर्ववेदेतिहासानां सारं सारं समुद्धृतं स तु संशयायामास महाराजं परीक्षितं प्रायोपविष्टं गंगायां परितं परमर्षिभिः कृष्णे स्वधामोपगते धर्मज्ञानादिभिः सह कलौ नष्टदृशामेष पुराणार्कोऽधुनैदितः तत्र कीर्तयतो विप्र विप्रर्षे भूरितेजसः अहं चाद्य गमं तत्र निविष्टस्तदनुग्रहात् सोहायं वः श्रावयिष्यामि यथाधीतं यथामति इति श्रीमद्भागवते श्रीमहापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषोप्याख्याने तृतीयोऽध्यायः।